अथैकविंशोऽध्यायः। विदुर उवाच स्वयंभुवस्य च मनोर्वंशः परमसम्मतः कथ्यतां भगवन् यत्र मैथुनेनैधिरे प्रजाः प्रियव्रतोत्तानपादौ सुतौ स्वयंभुवस्य वै यथा धर्मं जुगुपतुः सप्तद्वीपवतीं महीं तस्य वै दुहिता ब्रह्मन् देवहूतीति विश्रुता पत्नी प्रजापतेरुक्ता कर्दमस्य त्वया नघ तस्यां स वै महायोगी युक्तायां योगलक्षणैः ससर्ज कथिधा वीर्यं तन्मे शुश्रूषवे वद रुचिर्यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मणः सुतः यथा ससर्ज भूतानि लब्ध्वा भार्यां च मानवीं मैत्रेयो उवाच प्रजाः सृजेति भगवान् कर्दमो ब्रह्मणोदितः सरस्वत्यां तपस्तेपे सहस्राणां समादश ततः समाधियुक्तेन क्रियायोगेन कर्दमः सम्प्रपेदे हरिं भक्त्या प्रपन्न वरदाशुषं तावत् प्रसन्नो भगवान् पुष्कराक्षः कृते युगे दर्शयामास तं शक्तः शाब्दं ब्रह्म ददद्वपुः स तं विरजमर्काभं चितपद्मोत्पलस्रजं स्निग्धनीलालकव्रात वक्त्राब्जं विरजोऽम्बरं किरीटिनं कुण्डलिनं शङ्खचक्रगदाधरं श्वेतोत्पलक्रीडनकं मनः स्पर्शस्मितेक्षणं विन्यस्तचरणाम्भोज मंसदेशे करुत्मतः दृष्ट्वा खेव स्थितं वक्षः श्रियं कौस्तुभकन्धरं जातहर्षोपतन्मूर्ध्ना श्रितौ लब्धमनोरथः गार्भिस्त्वभ्यगृणात् प्रीति स्वभावात्मा कृताञ्जलिः। ऋषिरुवाच जुष्टं बताद्याखिलसत्त्वराशेः सा सेध्यमक्ष्णोस्तव दर्शनान्नः यद्दर्शनं जन्मभिरीड्य सद्भिः आशासते योगिनो रूढयोगाः ते मायया ते हतमेधसस्त्वत् पादारविन्दं भवसिन्धुपोतम् उपासते कामलवायतेषां राशीस कामन्निरयेऽपि ये स्युः तथा स चाहं परिवोढुकामः समानशीलां गृहमेधधेनुम् उपेयिवान्मूलमशेषमूलं दुराशयः कामदुघाङ्घ्रिपस्य प्रजापतेस्ते वचसाधीशतन्त्या लोकः किलायं कामहतोऽनुबद्धः अहं च लोकानुगतो वहामि बलिं च शुक्लानिमिषाय तुभ्यं लोकांश्च लोकानुगतान् पशुंश्च हित्वा श्रितास्ते चरणातपत्रं परस्परं त्वद्गुणवादसेधु पीयूषनिर्यापितदेहधर्माः न तेजराक्षभ्रमिरायुरेषां त्रयोदशारं त्रिशतं षष्टिपर्व षण्णेम्यनन्तच्छदीयतृणाभिः करालस्रोतो जगदाच्छिद्य धावत् एकः स्वयं सञ्जगतः शिश्रिक्षया द्वितीययात्मन्नधियोगमायया सृजस्य दः पासि पुनर्ग्रसिष्यसे यथोर्णनाभिर्भगवन् स्वशक्तिभिः नैतत्पदाधीशपदं तपेस्वितं यन्मायया नस्तनुषे भूतसूक्ष्मम् अनुग्रहाय स्वपि यर्हि मायया लसत्तुलस्यादनुवा विलक्षितः त्वं त्वानुभूत्योपरत क्रियार्थं स्वमायया वर्तितलोकतन्त्रं नमाम्यभीक्ष्णं नमनीयपाद सरोजमल्पीयसि कामवर्षं। ऋषिरुवाच इत्यव्यलीकं प्रणुतोऽब्जनाभस्तमाभभाषे वचसामृतेन सुपर्णपक्षो परिरोचमानः प्रेमस्मितोद्वीक्षण विभ्रमद्भ्रूः। श्रीभगवानुवाच विदित्वा तव चैत्यं मे पुरैव समयोजितत् यदर्थमात्मनियमैस्त्वयैवाहं समर्चितः तवै जातु मृषैव स्यात् प्रजाध्यक्षमदर्हणं भगवद्विदेष्वतितरां मयि सङ्घृपितात्मनां प्रजापतिसुतः सम्राण् मनुर्विख्यातमङ्गलः ब्रह्मावर्तं योधिवसन् शास्ति सप्तार्णवां महीं सचेह विप्रराजर्षिं महिषा शतरूपया आयास्वती दृक्षुस्त्वां परश्वो धर्मकोविदः आत्मजामसि तापाङ्गीं वयःशीलगुणान्वितां मृगयन्तीं पतिं दास्य त्यनुरूपायते प्रभो समाहितं ते हृदयं यत्रेमान् परिवत्सरान् सा त्वां ब्रह्मन् नृपवधूः काममाशु भजिष्यति यात आत्मभृतं वीर्यं नवधा प्रसविष्यति वीर्ये त्वदीये ऋषय आधासन्त्यञ्जसात्मनः त्वं च साम्यगनुष्ठाय निदेशम् उषत्तमः मयि तीर्थाकृताशेष क्रियार्थो मां प्रपत्स्यसे कृत्वा दयां च जीवेषु तत्त्वा चाभयमात्मवान् मय्यात्मानं सह जगत् द्रक्ष्यास्यात्मनि चापि मां सहाहं स्वांशकलया त्वद्वीर्येण महामुने तव क्षेत्रे देवहूत्यां प्रणयिष्ये तत्त्वसंहितां। मैत्रेय उवाच एवं तमनुभाष्याथ भगवान् प्रत्यगक्षजः जगामाबिन्दुसरसः
सरस्वत्या परिश्रितात् निरीक्षतस्तस्य ययावशेष सिद्धेश्वराभिष्टुतसिद्धमार्गः आकर्णयन् पत्ररथेन्द्रपक्षैरुच्चारितं स्तोत्रम् उदीर्णसाम अथ सम्प्रस्थिते शुक्ले कर्दमो भगवान् ऋषिः आस्ते स्म बिन्दुसरसि तं कालं प्रतिपालयन् मनुष्यन्दनमास्थाय शातकौम्भः परिच्छदम् आरोप्य स्वां दुहितरं सभार्यः पर्यटन्महीं तस्मिन् सुधन्वन्नहनि भगवान् यत्समादिशत् उपायादाश्रमपदं मुनेः शान्तव्रतस्य तत् यस्मिन् भगवतो नेत्रान् न्यपतन्नश्रुबिन्दवः कृपया सम्परीतस्य प्रपन्नेऽर्पितया भृशम् तद्वै बिन्दुसरो नाम सरस्वत्या परिप्लुतं पुण्यं शिवामृतजलं महर्षिगणसेवितं पुण्यद्रुमलताजालैः कूजत्पुण्यमृगद्विजैः सर्वर्तुफलपुष्पाढ्यं वनराजी श्रियान्वितं मत्तद्विजगणैर्घुष्टं मत्तभ्रमरविभ्रमं मत्तबर्हिणटाटोप महाभयन्मत्तकोकिलं कदम्बचम्पकाशोक करञ्जबकुलासनैः कुन्दमन्दारकुटजैश्च्यूतपोतैरलङ्कृतं कारण्डवैः प्लवैर्हंसैः कुररैर्जलकुक्कुटैः सारसैश्चक्रवाकैश्च चकोरैर्वल्गुपूजितं तथैव हरिणैः क्रोडैः श्वाविद्गवयकुञ्जरैः गोपुच्छैर्हरिभिर्मर्कैर्नकुलैर्नाभिर्वृतं प्रविश्य तत्तीर्थवरम् आदिराजः सहात्मजः ददर्श मुनिमासीनं तस्मिन् हुताशनं विद्योतमानं वपुषा तपस्युग्रयुजाचिरं नातिक्षामं भगवतः स्निग्धापाङ्गावलोकनात् तद्भयारितामृतकला पीयूषश्रवणेन च प्रांशुं पद्मपलासाक्षं जटिलं चीरवाससम् उपसंसृत्य मलिनं यथार्हणमसंस्कृतम् अथोटजमुपायातं निर्देवं प्रणतं पुरः स पर्यया पर्यगृह्णात् प्रतिनन्द्यानुरूपया गृहीतार्हणमासीनं संयतं प्रीणयन् मुनिः स्मरन् भगवदादेशम् इत्याह श्लक्ष्णया गिरा नूनं चङ्क्रमणं देव सतां संरक्षणाय ते वधाय च सतां यस्त्वं हरेः शक्तिर्हि पालिनी योर्केन्द्वग्नीन्द्रवायूनां यमधर्मप्रचेतसां रूपाणि स्थान आधत्से तस्मै शुक्लाय ते नमः न यदा रथमास्थाय जैत्रं मणिगणार्पितं विस्फूर्जच्चण्डकोदण्डो रथेन त्रासयन्नघान् स्वसैन्यचरणक्षुण्णं व्यपयन्मण्डलं भुवः विकर्षन् बृहतीं सेनां पर्यटस्संशुमानिव तदैव सेतवः सर्वे वर्णाश्रमनिबन्धनाः भगवद्रचिता राजन् भिद्येरन् बतदस्युभिः अधर्मश्च समेधेत लोलूपैर्व्यङ्कुशैर्नृभिः शयाने त्वयि लोकोऽयं दस्युग्रस्तो विनङ्क्षति अथापि पृच्छे त्वां वीर यदर्थं त्वमिहागतः यत्तद्वयं निर्व्यलीकेन प्रतिपद्यामहे हृदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां सहितायां तृतीयस्कन्धे एकविंशोऽध्यायः। श्रीकृष्णार्पणमस्तु।